नारायण मधवा गोविंद विष्णुमु श्रीधरुषी केश पद्मनाभधामोदर शर्षणवासुदेव प्रजुम्ना पुरुषोत्तवाजनाजना उपेन्द्र हरे श्रीकृष्णाई नमह श्रीकृष्णपरब्रम श्रीमहागणाधिपतिदेवताभ्यो नम ममो पात्री सद्गुश्रीडी साईनाथ दि� स्वामीदेवताशु शोभमुहुर्त

गुरुवा सरयुक्तायां युजमान युजमान्याः श्रीमान श्रीमदः श्रीमद गोत्रो दोष्याः पंचपाल गोत्रो दोष्याः सीता रामरिति ज्ञापकार्थे धर्मपत्नी जाम्बवती नाम देश्याः सुमार्श्याः किरण कुमार इति नाम देश्याः धर्मपत्नी नामे अखिला रामदेश्याः कुमारश्याः नागकार्तिक नाम देश्याः देवांश नाम जेष्याह सकुरुम्भानाम शेमस्तैरी धैरी वीर्या अभय आयुरा रोग्या अष्टे शुर्या विधर्मार धकाम्य मोक्ष चुदर विदामनो वांच विष्टकाम्या तपलसी चद्धम सी समत्त सत्गुरु श्रिडी साइना स्वामिदे मदा దివ్యసంపూర్ణ అనుగ్రహ ఆశ్వీర్వచన ప్రాతిఫల శిక్షం ఉన్నత పదవీ ఫల శిక్ష సమగ్ర సు శ్రీడీ సాయినాథ స్వామిదేవ దివ్యసంపూర్ణ ఆశ్రీర్వచన ప్రతిపదశిక్షం నవానా గ్రహానాం అత్యంత ఆనుకూల్యత సిరస్తు शशिवर्णं चतुर्भुजम् प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषम् पराशरात्मजं वन्दे शुकतातं तपोनिधिम् व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्म संसार बन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभ विष्णवे ॐ नमो विष्णवे प्रभ विष्णवे श्रीवैशम्पाय न उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवम् पुनरेवाभ्यभाषत युधिष्ठिर उवाच किमेकम् दैवतम् लोके किम् वाप्येकम् परायणम् स्तुवन्तः कङ्कमत्यन्त प्राप्नुयुर्माण शुभम् को धर्मः सर्वधर्माणाम् भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसार बन्धनात् श्रीभीष्म उवाच जगत् प्रभुम् देवदेवमनन्तम् पुरुषोत्तमम् स्तुवन्नाम सहस्रेण पुरुषः स ततोत्थितः तमेव नित्यम् भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन्नमस्य यजमानस्तमेव च अनादिनिधनम् विष्णुम् सर्वलोकमहेश्वरम् लोकाध्यक्षम् स्तुवन् नित्यम् सर्व भवेत् ब्रह्मण्यम् सर्वधर्मज्ञम् लोकानाम् कीर्तिवर्धनम् लोकनाथम् महद्भूतम् सर्वभूत भवद्भवम् एष मे सर्वधर्माणाम् धर्मोऽधिकतमो मतः यद्भक्त्या कुण्डली काक्षम् स्तवैरत्येन्नरः सदा परमम् यो महत् तेजः परमं यो महत्तपः परमम् यो महद्ब्रह्म परमं यः परायणम् पवित्राणाम् पवित्रम् यो मङ्गलानाम् च मङ्गलम् दैवतम् भूता च भूतानां यो व्य यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयम् यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रम् मे शृणु पाप यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि भक्ष्यामि भूतये ऋषिर्नाम्नाम् सहस्रस्य वेद व्यासो महामुनिः छन्दो तथा देवो भगवान् देवकी सुतः अमृतां शुद्भवो बीजम् शक्तिर्देवकी प्रसामाहृदयम् तस्य शान्त्यर्थे विनियुज्यते विष्णुम् जिष्णुम् महाविष्णुम् प्रभु विष्णुम् महेश्वरम् अनेकरूप दैत्यान्तम् नमामि पुरुषोत्तमम् अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्र महामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुच्छन्दः श्रीमहाविष्णु परमात्मा श्रीमन्नारायणो देवता अमृतांशोद्भवो भानुरिति बीजम् देव की नन्दन श्रेष्ठेति शक्तिः उद्भवः क्षोभणो देव परमो की की इति परमो मन्त्रः शङ्ख चक्रीति कीलकम् शार्ङ्गधन्वा गदाधर इत्यस्त्रम् रथाङ्ग पाणिरक्षोभ्य इति नेत्रम् त्रिसामासामधः सामेति कवचम् आनन्दम् परब्रह्मेति योनिः ऋतु सुदर्शनकार इति रिक्बन्धः श्री विश्वरूप इति ध्यानम् श्री महाविष्णु प्रीत्यर्थे सहस्र नाम जपे विनियोगः ज्ञानम् क्षीरोग्रह्त् प्रदेशे शुचि मणि विलसत् सैकते मौक्तिकाना मालास्थ स्फटिक मणि निभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्त पीयूष वर्षैः आनन्दीनः पुनीयादरि नरिण गदा शङ्ख पाणिर्मुकुन्दः भूः पादौ यस्य नाभिर्वीरसुरनिलश्चन्द्रूर्यौ च नेत्रे कर्णावाशा शिरोद्यौ दहनो यस्य वास्तेयमब्धिः अन्तस्थम् यस्य विश्वम् सुरनरखग गो भोगि गन्धर्व दैत्यैः चित्तम् रं रम्यते तम् धृभुवन वपुषुम् विष्णुमीशम् नमामि ॐ नमो भगवते वासुदेवाय शान्तारं भुजन पद्मनाभं सुरेशं, विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् लक्ष्मीकान्तं कमलनयनं योगि धृध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् मेघश्यामम् पीत कौशेय वासम् श्रीवत्साङ्कम् कौस्तुभोद्भासिताङ्गम् पुण्योपेतम् पुण्डरीकाय विष्णुम् वन्दे सर्वलोकैकनाथम् नमः समस्त भूतानामादिभूताय भूभृते अनेक रूपाय रूपा विष्णवे प्रभ विष्णवे सशङ्ख चक्रम् सकिरीत कुण्डलम् सपीत वस्त्रम् सरसि सहार नमामि विष्णुम् शिरसा चतुर्भुजम् छायायां पारिजातस्य हेम सिंहासनोपरि आसीनमम्बुदश्याममायताक्षमलङ्कृतम् चन्द्राननं चतुर्बाहुं श्रीवत् साङ्कित वक्षसम् रुक्मिणी सहितम् विश्वं विष्णुर्वशत्कारो भूतभव्यभवत्प्रभुः भूतृग्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदाम् नेत प्रधानपुरुषेश्वरः नारसिंहव पुरुश्रीमान् केशवः पुरुषोत्तमः सर्वः शर्वः शिवस्थाणुर्भूता दिर्निधिरं व्ययः सम्भवो भावनो भक्ता प्रभव प्रभुरीश्वरः स्वयम्भूष्यम्बुरादित्य पुष्कराक्षोमः स्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषि केश प्रभुः विश्वकर्मा मनुस्पष्टा स्थविष्ठस्थविरो ध्रुवः अग्राह्य शाश्वत कृष्णो लोहिताक्षप्रदर्दनः प्रभूतश्रित कुब्धाम पवित्रम् मङ्गलम् परम् ईशान प्राणद प्राणो ज्येष्ठ श्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्ष कृतज्ञकृतिरात्मवान् सुरेशः शरणम् शर्म विश्वरेतः प्रजा भवः अधः संवत्सरो व्यालप्रत्ययः सर्वदर्शनः अजत् सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषा कपिरमेयात्मा सर्वयोग विसृतः वसुर्वसुमनाः सत्यः समात्मा संविदः समः अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहु शिरा ब्रुर्योरी शुचिश्रवा अमृत शाश्वत स्थानुर्वरारोह महत सर्व्वास नोजनाद वेदो वेद वीरव्यंगो वेरांगो वेद वित्मी लोकाध्यक्षराध्यक्ष धर्म्यक्ष क्रता चुरात्मा चत्यूहशतुष चतुर भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदा द्विजः अनघो विजयो जेता विश्वयो निः पुनर्वसुः उपेन्द्रो वामनः प्रांशु रमोघुचिरूर्जितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महा क्तिर् महाद्युतिः अनिर्देश्य वपुश्रीवाण मे आत्मा महा महे मही भर्ता श्रीनिवासः सदङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदम्पतिः मरीचिद्दमनोऽहंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सु तपः पद्मनाभप्रजापतिः अमृत्युत्सर्वदृक्सिंहः सन्धाता सन्धि स्थिरः अजो दुर्मर्शस्ता विश्वुदात्मा सुरारिह गुरुर्गुरुतमो धाम सत्यः सत्य पराक्रमः निमिषो निमिष सग् वाचस्पतिरुदारधीः अग्रणी द्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षहस्रपाद आवर्तनो निवृत्तात्मा संवृतस् सम्प्रमर्दनः अधः संवत्तको भङ्गिरहिरो धरणीधरः धा सुप्रसाद प्रसन्नात्मा विश्व जन्धुर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्ट शिष्ट कृक्षुजिः सिद्ध सङ्कल्पसिद्धि दसिद्धि साधनः वृषा वृषभो विष्णुर् वृषोदरः वर्धनो वर्धमानश्च विविक्त श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुतो वसुः नैकरूपो बृहद्रूपश्युपि विष्टप्रकाशनः ओजस्तेजोद्युदि नरप्रकाशात्मा प्रतापनः वृद्धस्पष्टाक्षरो मन्त्रश्चन्द्राम् शुर्भास्कर द्युतिः अमृतां शुद्धवो भानुश बिन्धुः सुरेश्वरः औषधम् जगतः सेतुः सत्यधर्म पराक्रमः भूतभव्य भवन्नाथः पवनः पावनो नलः कामः काम कृत्कान्तः कामः कामप्रद प्रभुः नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टश्चिष्टेष्ट शिखण्डी न वृषः क्रोधः क्रोध विश्वबाहुर्महीधरः विश्व बाहुर्महीधरः अच्युत प्रतिथ प्राण प्राणदो वासवानुजः अपां निधिरधिष्ठानमप्रमत्त प्रतिष्ठितः स्कन्द स्कन्द धुर्यो वरदो वायुवाहनः वासुदेवो बृहद् पुरन्दरः अशोकस्तारणस्तार शूरः शौरिर्जनेश्वरः अनुकूलश्च तावर्तः पद्मी पद्मनि भेक्षणः पद्मगर्भः शरीरभृद् महर्धिर्ृद्धो वृद्धात्मा महाक्षोगरुडध्वजः अतुलशरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो मार्गो हेतुर्दमोदरः महीधरो महाभागो वेगवानमिताशनः उद्भवः क्षोभणो देवः श्रीगर्भ परमेश्वरः करणम् कारणम् कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परधिपरमस्पष्टस्तुष्ट पुष्टः शुभेक्षणः रामो विरामो विरतो मार्गो वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठ पुरुष प्राणप्राणद प्रणव पृतुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनकार परमेष्ठी परिग्रहः उग्रसंगत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणु प्रमाणं बीजमव्ययम् अर्थोऽर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्थमिष्ठो भूर्धर्म यूपो महामखः नक्षत्रक्षत्रे क्षमः क्षामः समीहनः यज्ञयिज्ञो महेज्ञश्च क्रतुः सत्रं सदा गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतस्सु मुखस् सूक्ष्म सुघोषस् सुखर सुहृ मनोहरो जिदक्रोधो वीर स्वापरस्ववशो व्यापी नैकात्मा नैककर्म वत्सरो वत्सरो वत्सी रत्नगर्भोधनेश्वरः धर्मकुब्धर्मकृद्धर्मी सदसक्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो